ॐ मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चपञ्चाशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चपञ्चाशे पाठे तत्र सर्वादौ अस्माभिः पश्यार्थैश्चानालोचने इति सूत्रं पठितम्। अस्य सूत्रस्य तत्र अर्थः दृष्टः इति अचाक्षुषज्ञानार्थैः धातुभिः योगे एते आदेशाः न स्युः। एते आदेशाः नाम तत्र वान्नावादयः आदेशाः तत्र ये अस्माभिः चतुस्सूत्र्या पठ्यमानाः सन्ति, पठिताः वा सन्ति, ते न भवन्ति इति तत्र उक्तम्। ततश्च तत्र उदाहरणम् अस्माभिः दृष्टं। चेतसा त्वां समीक्षते नाम अत्र समीक्षणं यद् वर्तते, समीक्षणक्रिया या वर्तते, समोपसर्गपूर्वक ईक्षधातुः यः अत्र क्रियापदे प्रयुक्तः वर्तते सः अनालोचनार्थकः वर्तते, आलोचनार्थकः न भवति। आलोचनं तु चाक्षुषज्ञानं भवति, तद्भिन्नं ज्ञानम् अनालोचनपरकं भवति इति अस्मिन् उदाहरणे दृष्टम्। ततः तत्र उक्तं परम्परासम्बन्धे अपि अयं निषेधः भवत्येव। भक्तस्तव रूपं ध्यायति इत्यत्र पारम्पर्येण तत्र ध्यायति न अन्वयः भवति। साक्षात् युष्मच्छब्दस्य युष्मच्छब्दान्तस्य ध्यायति न सम्बन्धः न भवति। तव इत्यस्य रूपेण अन्वयः भवति, न तु ध्यानक्रियया साक्षात् सम्बन्धः भवति। अतः अत्रापि भवति। यतोहि अत्र परम्परासम्बन्धे गम्यमाने अपि अयं निषेधः न प्रवर्तेत इत्यत्र मानम् अथवा प्रमाणं किमपि नास्ति इत्येतस्य विषयस्य स्पष्टीकरणम् अस्माभिः व्याख्यायां कृतम्। सम्यक्। ततः तत्र आलोचने तु भक्तस्त्वा पश्यति चक्षुषा नाम अत्र तु आलोचनार्थः गम्यमानः साक्षात् अस्ति एव। अतः तत्र तु एते आदेशाः भवन्त्येव। अतः प्रकृते त्वाम् इत्यस्य स्थाने त्वा इति आदेशः भवत्येव इत्युक्तम्। तदनन्तरम् अस्माभिः अग्रे सूत्रं पठितं। सपूर्वायाः प्रथमायाः विभाषा इति तस्य सूत्रस्य च अर्थः दृष्टः। यद् विद्यमानपूर्वात् प्रथमान्तात् परयोः अनयोः नाम तदेव तत्तद्विभक्त्यन्तयोः युष्मदस्मदयोः इत्यर्थः। अन्वादेशे अपि एते आदेशाः वा स्युः नाम अन्वादेशे सत्यपि एते आदेशाः वान्नावादयः ये आदेशाः वर्तन्ते ते विकल्पेन भवन्ति। तर्हि अत्र सूत्रे यानि निमित्तानि अन्वादेशे सत्यपि विकल्पार्थम् उक्तानि वान्नावादीनाम् आदेशानां विधानार्थं तादृशनिमित्तोपेतम् उदाहरणं तत्र मूले एव प्रदत्तं। भक्तस्त्वमपि अहं तत्र अपि इति अध्याह्रियते तेन हरिस्त्वां त्रायते समाम् इति। अत्र अन्वादेशः अस्ति, अतः प्रकृते त्वाम् इति
आदेशः न भवति, यतोहि विकल्पेन उच्यते। यस्मिन् पक्षे न भवति तत्पक्षीया एषा चर्चा तत्र कृता वर्तते। ततः त्वामा इति वा, नाम भक्तस्त्वमपि अहं तेन हरिस्त्वात्रायते समा, एवमपि पक्षे उदाहरणमत्र भवितुमर्हति। यतोहि अन्वादेशः वर्तते, विद्यमानपूर्वत्वं प्रथमान्तपदस्य वर्तते, यानि अन्यानि सर्वाणि निमित्तानि अपेक्षितानि सूत्रस्य तानि अत्र वर्तन्ते। अतः अन्वादेशे सत्यपि अत्र विकल्पः सिद्धो भवति इति भावः। समीचीनं। ततः प्रकृते एतावान् विषयः एव अस्माभिः तत्र गते पाठे पठितः। अयञ्च 55तमः पाठः अस्माकं क्रमे तत्र ग्रन्थस्यास्य सम्पूर्तिं गतः। अधुना तावत् अस्मदीये क्रमे अस्य ग्रन्थस्य न हलन्तपुल्लिङ्गप्रकरणस्य 55 पाठः सम्पन्नतां गतः। अधुना तावत् प्रकरणस्यास्य हलन्तपुल्लिङ्गप्रकरणस्यास्य 56 पाठः अस्माकं क्रमे तत्र भवति आरब्धः। तत्र 56 अस्मिन् पाठे अस्माभिः अग्रिमं सूत्रं पठनीयं वर्तते। तत्र युष्मदस्मच्छब्द सम्बद्धानि द्वित्राणि सूत्राणि इतोपि अस्माभिः चर्चनीयानि वर्तन्ते। प्रकृतप्रकरणे हलन्तपुंलिङ्गप्रकरणे प्रकरणान्तरे कदाचित् सूत्रान्तराणि अपि युष्मदस्मच्छब्दसम्बद्धानि अस्माभिः द्रष्टव्यानि स्युरेव। भवतु, पश्यामः। तत्र सूत्रम् अस्ति अग्रे सामन्त्रितम् इति। द्वैतीकं सूत्रमिदं भवति। तत्र तृतीयपादस्य 48 सूत्रं भवति। सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। सूत्रे प्रथमं पदं भवति सा, द्वितीयं पदं भवति आमन्त्रितम् इति। सम्यक्। तत्र सा इति प्रथमान्तं पदं भवति तच्छब्दस्य। सा, ते, ताः इत्यमुरीत्या रूपाणि हलन्तस्त्रीलिङ्गप्रकरणे अग्रे श्रोतुं लप्स्यन्ते तच्छब्दस्य। अस्तु, तर्हि सा इति प्रथमान्तं भवति, स्त्रीलिङ्गे भवति। आमन्त्रितम् इति च इति पदमपि नाम प्रथमान्तं भवति, परन्तु नपुंसकलिङ्गे भवति। तत्र का सा इति चेत् पश्यन्तु, व्याख्याता कथयति प्रातिपदिकार्थसूत्रोपात्ता प्रथमा सा इत्यनेन परामृश्यते इति। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यत्र सा इति अस्ति खलु। इत्यत्र या प्रथमा उक्ता खलु, सा प्रथमा अत्र सा इत्यनेन परामर्श्यते। यतोहि तस्मिन्नेव क्रमे तत्रैव पादे सूत्रात् अनन्तरम् इदं तत्र पठ्यते, नाम सामन्त्रितम् इति कथयति। सम्बोधने च इत्यतः सम्बोधने इत्यनुवर्तते। तस्मात् सम्बोधने इति पदं स्वीकुर्मः। तदाह सम्बोधने इत्यादिना नाम सूत्रार्थः द्रष्टव्यः। मूलं पश्यामश्चेत् तत्र उक्तं सम्बोधने या प्रथमा च सु औ जस् इति प्रत्ययत्रिकस्य नाम भवति। एवं किल।
तत्र यदि सम्बोधनार्थं सा प्रथमा प्रयुक्ता वर्तते तर्हि तदन्तं नाम तत्प्रथमान्तम् आमन्त्रितसंज्ञं स्यात्। तस्य संज्ञा आमन्त्रितम् इति भवति। विशिष्टा संज्ञा कृता वर्तते, किञ्च महासंज्ञा वर्तते, लघ्वी संज्ञा अस्ति इति नास्ति, महती काचित् संज्ञा अस्ति। तर्हि प्रकृते अयम् अर्थः अस्य सूत्रस्य भवति। किं प्रयोजनम् इति चेत् प्रयोजनम् अस्ति। प्रयोजनम् अग्रिमं सूत्रं भवति। अपि च महासंज्ञाकरणस्य किं प्रयोजनं? टि घु घि घ एवं रीत्या लघ्वी काचित् संज्ञा कुतः न कृता इति चेत् तद्विषये अपि चर्चा अग्रे करिष्यते। व्याख्याता कथयति तदन्तमिति प्रत्ययग्रहणपरिभाषा लभ्यम्। मूले उक्तं खलु सूत्रार्थकरणसमये किं सम्बोधने या प्रथमा तदन्तम् आमन्त्रितसंज्ञं स्यात्। तर्हि तत्र तदेव नाम प्रथमान्तं तच्च प्रथमा का प्रत्ययसमुदायः खलु, अथवा प्रत्ययाः तत्र भवन्ति। अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति परिभाषाद्वारा एतादृशः अर्थः लभ्यते इति भावः। अग्रे उच्यते महासंज्ञाकरणात् संज्ञाविधावपि तदन्तग्रहणम्। वस्तुतः संज्ञाविधौ तदन्तग्रहणं नास्ति इति अस्माभिः पूर्वं श्रुतं खलु। परन्तु सः नियमः अत्र न प्रवर्तते। कुतः? महासंज्ञाकरणात् इति। लघ्वी काचित् संज्ञा न कृता अस्ति, महती संज्ञा अस्ति एषा। अन्यथा लाघवप्रियः सूत्रकारः टि घूघ घि एतादृशमेव उक्त्वा कार्यं सम्पादयति। परन्तु आमन्त्रितम् एवं रीत्या महती काचित् संज्ञा कृता, अतः महती एषा संज्ञा तत्र तदेव नाम संज्ञाविधावपि तदन्तग्रहणम् अत्र ज्ञापयति। अन्यथा संज्ञाविधौ तदन्तग्रहणं नास्ति इति विषयः अपि अस्माभिः पूर्वं श्रुतः पठितः च। अग्रे अग्रे चापि पठिष्यते विस्तरेण। समीचीनम्। अग्रे कथयति अत एव हे है भो इत्यादीनामपि संज्ञा सिद्धा। नाम अतः कारणादेव, नाम यत्र प्रथमायाः श्रवणं साक्षात् न भवति, एवं खलु। यानि अव्ययभूतानि च वर्तन्ते, कानि? हे है भो इति। येषाञ्च सम्बोधनार्थे प्रयोगः क्रियते अव्ययानां, तेषामपि आमन्त्रितम् इति संज्ञा सिद्धा भवति। कुतः? महासंज्ञाकरणात् इति। यद्यपि हे है भो एवं खलु, इमानि अव्ययानि सम्बोधनवाचकानि अर्थात् सम्बोधनार्थे प्रयुज्यन्ते, एवं खलु। तथापि तत्र येषाम् अव्ययानां साक्षात् प्रथमान्तत्वं तु न दृश्यते, परन्तु अत्र या प्रथमा विहिता भवति तस्याः लुक् भवति। यतोहि अपदन्न प्रयुञ्जीत इति किल न्यायः कश्चन।
अतः अव्ययानि यानि सन्ति तेषामपि पदत्वसम्पादनाय तत्र सुबुत्पत्तिः क्रियते, पश्चात् तस्य सुबः लुक् भवति, अव्ययादाप्सुपः। अतः प्रकृते साक्षात् प्रथमायाः श्रवणं नास्ति, यद्यपि अत्र प्रथमा विहिता न विधीयते चेदपि प्रकृते सा प्रथमा सम्बोधनार्थं प्रयुक्ता वर्तते इति वक्तव्यस्य आवश्यकता अस्ति वा? यतोहि हे हैः भो एतानि अव्ययानि एव सम्बोधनार्थे प्रयुज्यन्ते, अतः तत्र सम्बोधनार्थपरक विभक्तेः प्रथमायाः अपेक्षा का, अतः सामान्यतयैव अत्र प्रथमा विधातुं शक्या किल, तस्याः अव्ययादाप्सुपः इत्यनेन लोपः। परन्तु महासंज्ञाकरणात् नाम व्याख्याता कं विषयम् अत्र उपस्थापयन् अस्ति इति चेत्, महासंज्ञाकरणात् सामन्त्रितमिति महासंज्ञाकरणात् एतेषां त्रयाणाम् अपि तत्र आमन्त्रितम् इति संज्ञा सिद्धा भवति। एवं खलु? अत्र वृद्धव्याख्यानं तु द्रष्टव्यं। यद्यपि व्याख्याता अस्माकं कृते वृद्धः एव, ज्ञानवृद्धः एव, सर्वात्मना वृद्धः एव, तथापि भाष्यादिषु एतादृशव्याख्यानं को अस्ति वा इति एतदर्थम् उद्ग्रन्थः अपि द्रष्टव्यः। अस्तु, सः विषयः अग्रिमः। सद्यः व्याख्याता किं कथयन्नस्ति इति तु अस्माभिः अत्र चिन्तनीयमेव। अस्तु, ततः आमन्त्रितसंज्ञा विहिता, सम्बोधनया प्रथमा तदन्तम् आमन्त्रितसंज्ञं स्यात् इति पठितम्। फलं तु अग्रिमं सूत्रं भवति। तत्र सूत्रं पठ्यते अग्रे, आष्टमिकं सूत्रं भवति। आमन्त्रितं पूर्वमविद्यमानवत् इत्यस्ति। तत्र आमन्त्रितम् इति एकं पदं भवति, तदिदं पदं प्रथमान्तं भवति। यथा गतसूत्रे द्वितीयाध्यायस्थे सूत्रे प्रथमान्तं पठितं, तद्वदत्रापि प्रथमान्तं भवति। पूर्वम् इत्यपि प्रथमान्तं भवति। अविद्यमानवत् इति तु अव्ययं भवति। इदम् अव्ययं कथं भवति इति वयं सुष्ठु जानीमः, यतोहि वति प्रत्ययविषये तद्धितेषु अस्माभिः विस्तरेण पठितम् अस्ति। सम्यक्। तत्र नाम अविद्यमानवत् कथं विग्रहः? न विद्यमानम् अविद्यमानं, तेन तुल्यम् अविद्यमानवत्, एवं रीत्या अत्र विग्रहः कर्तुं शक्यः। सम्यक्। ततः प्रकृते किं किम् अनुवर्तते इति चिन्तनीयम् अस्ति। पदस्य इति अधिकारः अस्माभिः यः पठितः खलु, तस्मिन् अधिकारे इदम् अन्तर्भवति। एवं किल? तत्र पदात् इति पठितं खलु, तत्र उक्तं पदस्य इति सूत्रं प्रथमाध्यायस्य 16 सूत्रं भवति। अतः तस्य अधिकारः क्व यावत् गच्छति इति चेत् अपदान्तस्य मूर्धन्यः, तत्तु सूत्रं तृतीयाध्यायस्य 55 सूत्रं भवति। ततः पूर्वमेव आमन्त्रितं पूर्वमविद्यमानवत् इति सूत्रं भवति। अतः पदस्य इति अधिकारे इदं सूत्रम् अस्ति। भवतु, अन्यः अर्थः प्रकृते एव स्पष्टः वर्तते। किं कथयति व्याख्याता? स्पष्टमिति, यतोहि मूले उक्तं स्पष्टं नाम सूत्रार्थः स्पष्टः एव अस्ति। कुतः कथयति? अनुवर्तनीयपदान्तराभावादिति भावः। नाम अन्यत् पदं नाम अधिकारं परित्यज्य अन्यत् पदं विशेषेण अत्र अनुवर्तनीयम् अस्ति इति नास्ति।
अनुवर्तनीयं वा अग्रिमसूत्रात् अपकर्षणीयं वा इत्यादिकं किमपि अत्र नास्ति। अतः प्रकृते तत्र सूत्रार्थः स्पष्टः अस्ति, परन्तु अस्माकं किं स्पष्टः अस्ति वा इति चिन्तनीयं। किं कथयति? आमन्त्रितं पूर्वम् अविद्यमानवत् इति कथयति। कोऽर्थः? अर्थात् तत्र पूर्वपदत्वेन यदि आमन्त्रितसंज्ञकं क्वापि अस्ति वाक्ये, सम्यक्, तत् अविद्यमानवत् भवति। न विद्यमानम् अविद्यमानं, नाम तत् नास्ति इतिवत् भवति। एवं खलु? तद्भवति तत्र, परन्तु तन्नास्ति इतिवत् भवति। नाम अयमपि एकः अतिदेशः एव वर्तते। यः अस्ति सः नास्ति इतिवत् क्रियते, त्वन्नासि इतिवत् क्रियते। एवं खलु? अतः तत्र अविद्यमानवद्भावः अत्र अतिदिश्यते इति भावः। वत्करणं यत्र क्वापि वयं शृणुमः तत्र अविद्यमानवद्भावः इति पुरतः आयाति खलु बुद्धौ। तद्वद् अत्रापि, नाम क्षन्तव्यः, वत्करणं यत्र कुर्मः तत्र अतिदेशः अस्माकं पुरतः उपस्थितः भवति खलु। तद्वद् अत्रापि। सम्यक्। आम्, तर्हि अग्रे कथयति, अग्रे साक्षात् उदाहरणे प्रविशति। उदाहरणमस्ति, अग्ने तव, मूले तावदेव लिखति, अग्ने तव, व्याख्याता कथयति, अग्ने तव श्रवो वयः इति ऋचि अग्ने इति अविद्यमानवत् इति। अग्ने तव श्रवो वयः, नाम इदं ऋचि ऋग्वेदस्य कस्याश्चित् ऋचः अयं भागः कश्चन। अत्र सम्बोधने या प्रथमा तदन्तं च यत् पदं तत् किम्? अग्ने इति अस्ति। सम्यक्। एतत् अविद्यमानवत् भवति। फलं किम्? अविद्यमानत्वस्य। तव शब्दस्य स्थाने ते इति न भवति इति, यतोहि तव इत्यस्य स्थाने ते इति भवति, ते मया वेकवचनस्य इत्यनेन यदि पदात् परतः षष्ठ्यन्तः युष्मच्छब्दः वर्तते तर्हि इति पूर्वं पठितं खलु। तर्हि प्रकृते अपि तस्य लक्षणस्य प्राप्तिः स्यात्, नाम तस्य सूत्रस्य प्राप्तिः स्यात्, परन्तु सा तु नापेक्षिता। अतः तत्र सूत्रकारेण प्रयोगम् अनुसृत्य नियमः क्रियते। तत्र अस्तु, अत्र तव इति मम शब्दानुशासनानुसारमपि रक्षितं भवतु, तस्य परिवर्तनं न भवतु, अतः इतः पूर्वं यद् वर्तते तद् विद्यमानं नास्ति इति वत् करोमि। तर्हि अग्ने इति अविद्यमानवत् यदा क्रियते तन्नास्ति एव इति कृत्वा तर्हि तत्र यत्किमपि पदमपि नास्ति, पदमेव नास्ति, तर्हि ततः परतः युष्मच्छब्दः षष्ठ्यन्तोऽपि नास्ति। षष्ठ्यन्तं यदि नास्ति तर्हि निमित्ताभावात्, निमित्तं किं? पदं किञ्चन अपेक्षितं खलु। ततः परतः विद्यमानस्य एव ते इति आदेशः अथवा मानवादयः आदेशः भवितुमर्हन्ति। अतः तव इत्यस्य स्थाने सः आदेश एव न भवति। एवं खलु। अतः तत्र तव इति तथैव तिष्ठति। अग्रे कथयति, अस्मिन् विषये अपि अग्रे कथयिष्यति।
अग्रे कथयति देवाः अस्मान् इत्यत्र देवशब्दः अविद्यमानवत् मूले पश्यन्तु देवाः अस्मान् पाहि अत्रापि सम्बोधने या प्रथमा तदन्तं यत्पदं तद् भवति देवाः इति सुवौजस् इति अतः अत्र प्रयोगे देवशब्दः यः वर्तते नाम देवशब्दः सम्बोधनान्ततया अथवा सम्बोधनत्वेन यः प्रयुक्तः वर्तते देवाः इत्येवं तत्र सः अविद्यमानवत् नाम तत्पदम् अविद्यमानवत्वं प्राप्नोति नास्ति इति कृत्वा एव नाम तत्र तत्पदं नास्ति एव इति कृत्वा एव अस्मान् इत्यत्र अथवा इत्यस्य स्थाने नौ नैव बहुवचनं खलु अस्मान् आम् वः इति आदेशः न भवति एवं खलु अस्मान् इति तथैव तिष्ठति अग्रे मूले उदाहृतम् अग्नेनय कथयति तत्र इति रिचि अग्ने अविद्यमानवत् इति नाम प्रकृते तु वयं नाम अग्नेन यसुपथाराये अस्मान् तत्र नाम सम्बोधनयुक्तं पदं भवति किम् अग्ने तत् अविद्यमानवत्वं प्राप्नोति एवं खलु तद् नास्ति इति वदेव अग्रे कथयति अत्र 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 युष्मच्छब्दः न दृश्यते खलु न तु अस्मच्छब्दः दृश्यते एवं किल अतः नाम यावान् भागः प्रस्तुतः मूले अग्नेनय यद्यपि तद्रिचि अग्रे अस्ति किम् अस्मान् अग्नेनयसुपथारा ये अस्मान् परन्तु तत्र विद्यमानस्य अस्मान् इत्यस्य विषये न उच्यते अत्र तु सम्बोधनात्मकत्वं यत्र वर्तते तस्य अविद्यमानत्वस्य फलविषये उच्यमानं वर्तते सम्यक् तर्हि अग्नेनय इत्यत्र कः विशेषः अस्ति नाम अत्र तु वान्नावादि आदेशविषय आदेशप्राप्तिः नास्ति परन्तु अत्र भिन्नः कश्चन विषयः अस्ति तदपि श्रोष्यते सद्यः अन्यदुदाहरणमपि कथयन् अस्ति किं कथयति अग्न इन्द्रवरुण इति कथयति अग्न इन्द्रवरुण इति रिचि एवं रीत्या अन्या काचित् ऋक् तस्याः भागः अयं कथयति इति रिचि अग्ने इति अविद्यमानवदिति भावः इति एवं खलु अग्ने इति सम्बोधनं तत्र वर्तते अतः तस्य अविद्यमानत्वं तत्र उच्यते तर्हि अस्तु अग्ने तव शवो वयः इत्यत्र अपि च देवाः हे देवाः अस्मान् पाहि इत्यत्र वा हे इति स्पष्टतार्थं मया उपयुज्यमानं वर्तते एवं पूर्वमपि हे अग्ने तव शवो वयः हे देवाः अस्मान् पाहि इत्यत्र तु अवगम्यते यत् तव अस्मान् इत्यनयोः द्वयोः स्थाने ते नः अस्मान् इत्यस्य स्थाने नः इति आदेशः मया पूर्वं वः इति आदेशः उक्तः खलु न तत्तु असङ्गतं वः तु युष्मच्छब्दसम्बद्धः भवति नः इति अस्मच्छब्दसम्बद्धः भवति अतः तत् परिष्करणीयं कथयति हे देवाः अस्मान् पाहि नाम अत्र पूर्वयोः सम्बोधने विद्यमानयोः पदयोः
तत्र तन्नाम तदेव ते इति नाम सम्बोधने विद्यमानयोः पदयोः अविद्यमानवत्वात् तव इत्यस्य स्थाने ते, अस्मान् इत्यस्य स्थाने च नः इति आदेशः न भवति इति तु अवगम्यते। परन्तु अग्नेनय, अग्न इन्द्रवरुण इत्यादिषु सम्बोधने यत् पदं वर्तते आरम्भे एव किम् अग्ने, अग्न इन्द्र इत्यत्रापि अग्ने इत्येव वर्तते। शाकल्यलोप व्यवस्थाकारणात् तत्र यकारः न श्रूयते। सम्यक् एवं खलु। तर्हि अत्र किं फलम् इति चेत् तदेव कथयति व्याख्याता। ततः किमिति आह एवं खलु। नाम अत्र अविद्यमानवत्वम् अनयोः कृतं, तर्हि तस्य फलं किम् अस्ति अत्र? अत्र तु युष्मच्छब्दो वा अस्मच्छब्दो वा तथा रीत्या साक्षात् न दृश्यते। नाम यावान् ऋचः भागः स्वीकृतः मूले उदाहरणत्वेन कथयति। इहेति मूले पश्यामः। आम्, इह युष्मदस्मदोः आदेशः तिङ्निघातः आमन्त्रितनिघातश्च न भवति। आमन्त्रितनिघातश्च न, आम्, चकारग्रहणेन वाक्यद्वयमत्र कुर्मः। इह नाम सर्वेषु अपि उदाहरणेषु 4 उदाहरणानि यानि दत्तानि सन्ति, तेषां चतुर्णाम् अपि उदाहरणानां विषये कथयन्नस्ति। वाक्यद्वयं कर्तव्यम् अस्य वाक्यस्य। किम्? इह अर्थात् अग्ने तव देवाः अस्मान् पाहि इति उदाहरणद्वये युष्मदस्मदोः आदेशः न इति अन्ते विद्यमानः यः न अस्ति तत्र अन्वयः इति एकं वाक्यं। तदनन्तरं तिङन्तनिघातः आमन्त्रितनिघातः च न इति अपरं वाक्यम् अपि अत्र अस्माभिः ज्ञेयम्। अग्रे कथयति इहेति कथयति अग्ने तव इत्यत्र देवास्मान् इत्यत्र च पूर्वं पठितमेव उदाहरणद्वयम् उपरि प्रदत्ते उदाहरणचतुष्टये आद्यम् उदाहरणद्वयमिदं। कथयति युष्मदस्मदोः तेन सौ आदेशौ न भवतः। न ते इति आदेशः तव इत्यस्य स्थाने केन तत्र तेमयावेकवचने तेमयावेकवचनस्य इत्यनेन, अपि च नस् इत्यपि आदेशः तत्र न भवति। तत्र वस्नसौ इति आदेशौ पूर्वं पठितौ खलु, तेन इति भावः। केन? बहुवचनस्य वस्नसौ इत्यनेन। सम्यक् न भवतः। कुतः? यतोहि पूर्वं विद्यमानम् अविद्यमानवत् क्रियते खलु। अतः तत्रापि पूर्वं किम् आमन्त्रितसंज्ञकं यद् भवति तस्य आमन्त्रितसंज्ञाचकस्य भवति इति सामन्त्रितम् इत्यनेन अस्माभिः पठितमेव। सम्यक् अग्रे कथयति तव अस्मान् इत्यनयोः पदातपरत्वाभावात् पादादौ स्थितत्वाच्च। नाम पदातपरत्वं न लभ्यते। अग्ने तव इत्यत्र तव इत्यस्य देवास्मान् इत्यत्र च मया देवाः अस्मान् इति उच्यमानमस्ति, तदपि अशुद्धं, परिष्करणीयं। देव अस्मान् इति अस्ति, तत्र सवर्णदीर्घः अस्ति तावदेव। हे देव अस्मान् इति। मम भ्रमवशात् तत्र सकारद्वयम् अस्ति वा इति, देवास्मान् इति तथा कथं भवति? अतः सः अपि दोषः मम भवद्भिः परिमार्जनीयः। देव अस्मान् इत्येवं तत्र वर्तते। अस्तु, आं, तर्हि किं पदात् परत्वं नास्ति इति कृत्वा अनयोः स्थाने आदेशाः न भवन्ति।
ये पूर्वं विहिताः प्रकृते तेन सौ इत्येतौ आदेशौ न भवतः। अस्तु, अग्रे कथयति अग्ने नया। इदानीं तदेव या अस्माभिः जिज्ञासा आरब्धा आसीत्। अग्ने नया, अग्न इन्द्रवरुण, तस्य यद्यपि मूले उक्तमेव उत्तरं किं तिङन्तनिघातः आमन्त्रितनिघातश्च न इत्युच्यते। एवं खलु? तर्हि तत्र कथयति, नाम तिङन्तनिघातः नाम कः, कथं भवति, कथञ्च अत्र यदि अग्ने इति सम्बोधनपदं स्यात् तर्हि तिङन्तनिघातः आमन्त्रितनिघातः च कथमत्र प्राप्यमाणः भवति, केन केन प्राप्यमाणः भवति इति एतस्मिन् विषये अग्रे विवरणं कथयति व्याख्याता। कथयति अग्ने नय इत्यत्र नय इति तिङन्तस्य तिङ् इति अनुदात्तत्वं न भवति। एवं खलु? एकं सूत्रम् अस्ति, स्वरप्रकरणे पठिष्यते। तेन सूत्रेण नाम किं तद् तिङः इत्यनेन सूत्रेण अनुदात्तत्वं तु न भवति इत्युच्यते। सम्यक्। कुतः तदुच्यते? तस्य अर्थः ज्ञेयः खलु, तदैव ज्ञास्यते। कथयति अतिङन्तात् पदात् परं तिङन्तं निहन्यते, निहन्यते नाम अनुदात्तः क्रियते इति हि तदर्थः। सम्यक्। तिङन्तं तिङः नाम अतिङः तिङ्, तत्र अतिङः इति पञ्चमी भवति। तिङ् अतिङः अर्थात् अतिङः तिङ् यः वर्तते सः निहन्यते नाम तस्य अनुदात्तस्वरः क्रियते इति अग्रे पठ्यते। तत्र अन्यानि अपि प्रयोजनानि भवन्ति, नाम स्वरभेदेन अर्थभेदादिविचारः अपि तत्र क्रियते। सम्यक्। कथयति इह च अग्ने इति अतिङन्तस्य अविद्यमानवत्वात्, अग्ने इति यद्वर्तते तस्य अविद्यमानवत्वं क्रियते। अतिङन्तात् परत्वाभावात्, इदानीं तिङपि नास्ति अतिङपि नास्ति, किमपि नास्ति। तिङन्तात् पूर्वं तिङन्तं किं नय इत्यस्ति। कथयति अतिङन्तात् परत्वाभावात् नानुदात्तत्वम्, अत्र अनुदात्तत्वं नापेक्षितम्, अतः अनुदात्तत्वं वार्यते। अत्र शब्दानुशासनरीत्या अपि अनुदात्तत्वस्य निवारणं क्रियते। यद्यपि वेदे तु न श्रूयमाणमेव अस्ति, तथापि। सम्यक्। इदानीम् अग्रिम उदाहरणे चर्चां करोति। नाम तत्रैव अग्न इन्द्रवरुण इति खलु उक्तं। कथयति अग्न इन्द्रवरुण इत्यत्र तु आमन्त्रितस्य इति सर्वानुदात्तत्वं न भवति इति। कः आमन्त्रितस्य च, कः आमन्त्रितस्य च इत्यस्य अर्थः इति चेत् तत् कथयति पदात् परम् आमन्त्रितं निहन्यते इति हि तदर्थः। सम्यक्। पदात् परं यद् आमन्त्रितसंज्ञकं वर्तते तत् निहन्यते। सम्यक्। नाम तस्य अनुदात्तत्वं क्रियते इति तस्य अर्थः वर्तते। तदेव कथयति इह च, अग्रे पश्यन्तु, इह च अग्ने शब्दस्य नाम सम्बोधने अग्ने इति शब्दः यः श्रूयमाणः वर्तते तस्य, अथवा यत् पदं श्रूयमाणं वर्तते इति तस्य अविद्यमानवत्वेन, नाम अविद्यमानवत्वाभावः इति दृश्यते। तर्हि तत्र नास्ति एव, नास्ति इति कृत्वा पदात् परत्वाभावात्, नाम पदात् परत्वमेव अत्र न लभ्यते। इन्द्रशब्दस्य नानुदात्तत्वम्, इन्द्रशब्दः यः वर्तते तस्य आमन्त्रितस्य च इत्यनेन सर्वानुदात्तत्वं न भवति इति भावः। कथयति
एवं वरुणशब्दस्यापि नानुदात्तत्वम् एवं खलु। वरुण नाम तस्मिन्नेव मन्त्रे हे इन्द्रवरुण, यः वरुणशब्दः प्रयुक्तः तस्यापि अनुदात्तत्वम् अत्र न भवति। कुतः इति चेत् कथयति, ततः प्राचीनयोः अग्ने इन्द्र इत्यनयोः अविद्यमानवत्वात्। ओः, पश्यन्तु, अवधानं कुर्वन्तु, तत्र इन्द्र इत्यपि आमन्त्रितसंज्ञक एव वर्तते। एवं खलु। तर्हि कियद् अनुसन्धानं युक्त्या कृतवान् अस्माकं सूत्रकारः। अहो महद्वैलक्षण्यं तदीयस्य परिश्रमस्य, अथवा महद्वैलक्षण्यम्, अथवा महत् अनितरसाधारणत्वं च अस्तु। तर्हि वरुण इति यः वर्तते तदपि सम्बोधने एव वर्तते। अतः तस्यापि प्रकृते आमन्त्रितस्य च इत्यनेन अनुदात्तत्वं न भवति। ततः प्राचीनयोः नाम प्राक्तनयोः, प्राचीन शब्दस्य अर्थः नाम बहु पुराकाले, सहस्रात् वर्षेभ्यः पूर्वं, शतात् वर्षेभ्यः पूर्वं, वर्षात् पूर्वं च इति एव अर्थः न। प्राचीनं न प्राक्तनम् एवं खलु। यद्यपि यत् प्राचीनम् अस्माभिः यस्मिन् अर्थे प्रयुज्यते तद् न शतात् वर्षेभ्यः प्राक्तनं, तत्रापि प्राक्तनम् इत्यपि प्रयोगं कुर्मः, अतः अर्थे भेदः नास्ति। परन्तु प्राचीनशब्दम् अत्र दृष्ट्वा, अरे बहु प्राचीनं, शतात् वर्षेभ्यः प्राक्तनं, एतादृश अर्थभ्रमः न भवतु। तत्र समान एव अर्थः वर्तते। प्राक्तनं क्षणात् प्राक्तनमपि भवितुमर्हति, ततोपि प्राक्तनं भवितुमर्हति, किञ्च कालविषय एव अयं नास्ति। पूर्वत्वं, परत्वं, प्राक्तनत्वं नाम पूर्वत्वम् इति, तद् कालत्वेन एव तादृशं प्राक्तनत्वम् अनुमेयम् इति नास्ति। परन्तु तदेव शब्देषु, वर्णेषु, वस्तुषु अपि तत् प्राक्तनत्वं, परतरत्वम् इति सर्वम् अस्माभिः कर्तुं शक्यते। तर्हि प्रकृते नाम तादृशः अर्थः तत्र अस्ति। तदेव कथयति, प्राचीनानां वरुण क्षन्तव्यः, किमुक्तं, प्राचीनयोः नाम वरुण इत्येतस्मात् पूर्वं विद्यमानयोः प्राक्तनयोः, कयोः, अग्न इन्द्र इत्येतयोः अपि अविद्यमानवत्वं भवति। कुतः? सम्बोधनत्वं वर्तते, उभयोः आमन्त्रितसंज्ञा वर्तते। एवं खलु। अतः वरुण इत्यस्यापि अनुदात्तत्वम् आमन्त्रितस्य च इत्यनेन न भवति। आमन्त्रितस्य च इति सूत्रं, किञ्च तिङ्दिङः इति च सूत्रं तत्र स्वरप्रकरणे अनुपदमेव अग्रे पठिष्यते अस्माभिः। सम्यक्। इति मूले सर्वदा नाम तत्र इह युष्मदस्मदोः आदेशस्तिङन्तनिघातः आमन्त्रितनिघातश्च न इति अस्याः पङ्क्तेः स्पष्टीकरणम् अस्माभिः प्राप्तम्। आमन्त्रितसंज्ञायाः किं प्रयोजनं, प्रकृते अविद्यमानवद्भावातिदेशस्य च किं प्रयोजनम् इति वैदिकैः उदाहरणैः तत्र अस्माभिः दृष्टम्। समीचीनं। ततः किम् अग्रे उच्यते, कः विचारः अस्ति अग्रे ग्रन्थे, अपि च व्याख्याता कथं तत्र प्रवेशयन्नस्ति अस्मान् इति पश्यामः। कथयति अग्रे व्याख्यातारम् आदौ पश्यामः। ननु सर्वदा रक्ष देवनः इत्यत्र कथन्न सादेशः, एवं खलु इति किञ्चन वाक्यम् अथवा पद्यांशः अपि भवितुमर्हति। तत्र उच्यते हे देव सर्वदा अस्मान् रक्ष इति तत्र अन्वयः, नाम एवं रीत्या तत्र अन्वयः ज्ञातुं शक्यः।
कथयति इत्यत्र कथं न सादेशः नाम अत्र न सादेशः कथं सम्यक् कथयति देव इत्यस्य अविद्यमानवत्वात् एवं खलु देव इति तत्र आमन्त्रितसंज्ञकः वर्तते तस्य च आमन्त्रितं पूर्वमविद्यमानवत् इत्यनेन अविद्यमानवत्वं भवति अविद्यमानत्वम् अस्ति यदि तर्हि ततः परतः विद्यमानस्य नः इत्यस्य क्षन्तव्यः अस्मान् इत्यस्य नः इति आदेशः कुतः कथयति इत्यतः आह अतः कथयति किं कथयति पश्यन्तु मूले समाधानमस्ति सर्वदा रक्ष देवनः इत्यत्र तु देवस्य देव इत्यस्य विद्यमानवद्भावे अपि ततः प्राचीनं रक्ष इत्येतदाश्रित्य आदेशः मन्ये भवद्भिः स्पष्टीकृतं स्यात् अर्थः अवगतः स्यात् तथापि वदामि अत्र भवतु देव इत्यस्य आमन्त्रितसंज्ञकस्य अविद्यमानवत्वम् अस्ति चेत् किं सः नास्ति तर्हि ततः अपि पूर्वं यदस्ति रक्ष इति क्रियापदं लोटि मध्यमपुरुषे एकवचने च यद्भवति तत्तु अस्ति खलु तस्य तु आमन्त्रितसंज्ञा नास्ति सम्बोधनादिविषयाभावात् अतः तत्र ततः प्राचीनं नाम प्राक्तनं नाम यस्य अत्र सिद्धवद्भाव अविद्यमानवत्वं यस्य उक्तं कस्य उक्तं देवा इति सम्बोधने विद्यमानस्य उक्तं ततः यत् प्राचीनं किं रक्षा तदेव मूले अपि उक्तं प्राचीनो रक्ष इत्येतदाश्रित्य तदाश्रित्य नाम तत्तु पदमेव खलु सुबन्तं वा तिङन्तं वा यत्किमपि पदमपेक्षितं तत्तु पदमेव अतः ततः परत्वात् अस्मान् इत्यस्य नः इति आदेशः अत्र वक्तुं शक्यते नस् इति आदेशः बहुवचने वस्नसौ इत्यनेन सम्यक् इदानीमग्रे उच्यते लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि इति प्रसिद्धः पौराणिकश्लोकः प्रतापरुद्रते ख्यातिः इति प्रायः प्रतापरुद्रीयं वा अथवा न ज्ञायते काव्यान्तरस्य वा श्लोकः भवितुमर्हति तत्रत्यं वचनं भवितुमर्हति एवं खलु तर्हि लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि इत्यत्र लक्ष्मीपते सम्बोधनमस्ति आमन्त्रितसंज्ञा अस्ति तस्य अग्रे कथयति प्रतापरुद्रते ख्यातिः प्रतापरुद्र इत्यत्र सम्बोधनं वर्तते आमन्त्रितसंज्ञा तस्य वर्तते अतः अत्र उभयोः आमन्त्रितसंज्ञायाम् आमन्त्रितं पूर्वमविद्यमानवत् इत्यनेन अविद्यमानवद्भावः स्यात् खलु अविद्यमानवद्भावः यदि अस्ति तर्हि तत्र कथं तव इत्यस्य स्थाने ते इति आदेशः कृतः अथवा दृश्यते येषु लौकिकप्रयोगेषु प्रतापरुद्रते ख्यातिः इत्यत्रापि कथं वा तस्य श्रवणं वा न वा कथयति इत्यादौ तु ते इति नाम समाधानं कथयन्नस्ति इत्यादौ तु ते इति विभक्तिप्रतिरूपकम् अव्ययम् इति इदं मूले अनुक्तः विषयः व्याख्यात्रा उच्यमानः वर्तते अस्य स्वकीयम् अनुसन्धानम् इदं भवितुम् अर्हति अथवा शेखरवोपि द्रष्टव्यः कदाचित् तत्र इदं चर्चितं वा इति अस्तु न चर्चितं स्यात् अन्यथा अत्र तस्य उद्धरणं ददाति स्म भवतु नाम आं तर्हि किं कथयति इत्यादौ तु ते इति विभक्तिप्रतिरूपकम् अव्ययं नाम इदम् अव्ययम् अस्ति भोः विभक्तिप्रतिरूपकं युष्मदर्थे प्रयुज्यमानम् अव्ययम् इदं भवति विभक्तिप्रतिरूपकम् अव्ययं नाम विभक्तिवत् दृश्यते तत्
यथा ते इत्यपि कस्यचित् स्थाने विहितः आदेशः एव वर्तते खलु, अतः तस्यापि विभक्तित्वं वर्तते, विभक्त्यन्तत्वं वर्तते। विभक्तिप्रतिरूपकाणि अपि अव्ययानि भवन्ति, नाम विभक्तिवत् दृश्यन्ते, यथा प्रायेण तृतीया भासते, परन्तु तद् अव्ययं। कुतः? तत्र नियमः अस्ति, विभक्तिप्रतिरूपकम् अव्ययं भवति इति अचिरेण एव, नाम केभ्यश्चित् दिनेभ्यः अनन्तरं हलन्ताधिकारं समाप्य अव्ययप्रकरणे वयं द्रक्ष्यामः। सम्यक् एवं खलु। कथयति, तत्र आमन्त्रितस्य अविद्यमानवत्वात् युष्मत् शब्दस्य पादादिस्थत्वात् इति। विभक्तिप्रतिरूपकम् अव्ययमिति अस्ति खलु। कुतः इत्थं तत्र स्वीक्रियते? नाम आमन्त्रितं यद् वर्तते तस्य अविद्यमानवत्वं वर्तते। लक्ष्मीपते इत्यस्य, प्रतापरुद्र इत्यस्य च। कथयति युष्मत् शब्दस्य पादादिस्थत्वात्। युष्मत् शब्दः यः वर्तते सः पादादौ भवति। यदि युष्मत् शब्दः अस्ति तत्र इति यदि स्वीकुर्मः तर्हि तथा चेत् ते इत्यस्य, नाम तव इत्यस्य, नाम उभयत्रापि ते अङ्घ्रियुगं तव ते ख्याति इति उभयत्रापि ते इति आदेशः तव इत्यस्य स्थाने न भवेत् खलु इति उच्यते। अतः तत्र उपायः उच्यते, भोः अस्तु, अत्र वयं युष्मत् शब्दमेव न स्वीकुर्मः, अत्र विभक्तिप्रतिरूपकम् अव्ययं स्वीकुर्मः। अव्ययानां तु प्रकृतिः नास्ति, प्रत्ययः नास्ति, तानि तु यथावत् स्वीकर्तव्यानि भवन्ति। आम्, पदत्वसम्पादनाय सुबुत्पत्तिः क्रियते, ततः तस्यापि लोपः जायते तत्र अव्ययादाप्सुपः इत्यनेन। परन्तु कानिचन अव्ययानि भवन्ति, तेषां प्रकृतिः अपि कल्प्यते, तच्च अव्ययीभावसमासप्रकरणादिषु अग्रे पठिष्यते। समीचीनम्। अग्रे उच्यते, एवम् इति मूले पश्यन्तु। पङ्क्तिं पठामः एकवारं, पुनः व्याख्यातम् आगच्छामः। एवम् इमं मे गङ्गे यमुने इति मन्त्रे यमुन इत्यादिभ्यः प्राचीनानाम् आमन्त्रितानाम् अविद्यमानवद्भावेऽपि मे शब्दमेव आश्रित्य सर्वेषां निघातः इति। विषयः स्पष्टः जातः स्यात्, तथापि वयम् अत्र निश्चयेन चर्चां करिष्यामः, चिन्ता मास्तु, व्याख्यानमपि द्रक्ष्यामः। कथयति, एवमिति व्याख्यातारमनुसरामः। इमं मे गङ्गे यमुने इति कश्चन मन्त्रः। अत्र वयं पश्यन्तः स्मः, गङ्गे इति सम्बोधनम् अस्ति, यमुने इत्यपि सम्बोधनम् अस्ति। सम्यक्। कथयति, इति मन्त्रे, नाम एतस्मिन् मन्त्रे सर्वेषां निघातः इत्यन्वयः। सर्वेषामपि अत्र निघातो भवति, एवं खलु। नाम निघातः नाम अनुदात्तत्वम्। अन्ते अन्वयः अस्ति, नाम मूले या पङ्क्तिः उक्ता, इमं मे गङ्गे यमुने इति मन्त्रे अन्ते उक्तं सर्वेषां निघातः, नाम सर्वेषां निघातः नाम अनुदात्तत्वं भवति इति। कथयति, आमन्त्रितस्य च इति अनुदात्तत्वम् इत्यर्थः। नाम आमन्त्रितस्य च इत्यनेन अनुदात्तत्वं भवति इत्यर्थः। कः तस्य अर्थः उपरि उक्तः व्याख्यात्रा? पदात् परम् आमन्त्रितं निहन्यते इति हि तदर्थः। पदात् परत्वं यदि किमपि आमन्त्रितसंज्ञकं भवति, आमन्त्रितसंज्ञा च कस्य इति अस्माभिः पठितं, तन्निहन्यते नाम तस्य निघातः क्रियते इति भावः। सम्यक्।
कथयति सर्वशब्दं विशिनष्टि नाम सर्वेषां निघातः इति अस्ति खलु। तत्र सर्वशब्दे कः विशेषः वर्तते तद् व्याख्याति अथवा तद् कथयति एवं खलु। तत्र इदं यत् क्रियापदं वयं पश्यन्तः स्मः विशिनष्टि तत्र नाम वि उपसर्गपूर्वक शिश्ल् इति धातुः भवति। सः विशेषणार्थे अपि भवति, विशेषेण कथनार्थे अपि भवति, क्वचित् विशरणार्थे, विशरणं नाम मारणं, हिंसनं, विनाशः, क्वचित् विशरणार्थे अपि स्वीक्रियते कैश्चित्, परन्तु प्रकृते तु तदेव विशेषार्थे स्वीकर्तुं शक्यते, विशेषतया कथनार्थे। सर्वशब्दं विशिनष्टि नाम तत् कथयति किं यमुन इत्यादिभ्यः प्राचीनानां नाम मन्त्रं वर्तते। इमं मे गङ्गे यमुने नाम इति मन्त्रे मूले उक्तं खलु, इति मन्त्रे यमुने इत्यादिभ्यः प्राचीनानां कथयति इति आदिः येषाम् इति विग्रहः कस्य इत्यादिभ्यः इत्यस्य इति आदिः येभ्यः नाम यमुने इति आदिः इत्यादिभ्यः नाम इति आदिः येषाम् इत्यादिभ्यः प्राचीनानां नाम इत्यादयः ये वर्तन्ते तेभ्यः प्राक्तनानाम् आमन्त्रितानाम् अविद्यमानवद्भावे अपि कथयति व्याख्याता आदिना सरस्वती शुतुद्री इत्यनयोः ग्रहणम् एवं खलु। इति आदिः अस्ति येषां तर्हि यमुने एतदनन्तरं नाम एतद् मन्त्रं यदि पश्यामः तर्हि एतद् मन्त्रानन्तरं तत्र नाम इत्यादिभ्यः प्राक्तनानाम् इति खलु उच्यमानं वर्तते। तर्हि अत्र अस्मिन् मन्त्रे तत्र सरस्वती इति शब्दोऽपि वर्तते, शुतुद्री इति शब्दोऽपि वर्तते, तयोः अपि ग्रहणमत्र क्रियमाणं वर्तते। कथयति तद्गुणसंविज्ञानो भूरिः तद्गुणसंविज्ञानः बहुरिः तद्गुणसंविज्ञानः च बहुरिः इति अस्माभिः सर्वादीनि सर्वनामानि इत्यत्र श्रुतं सम्यक्। कथयति यमुने सरस्वती शुतुद्री इत्येतेषु एकैकस्मात् प्राचीनानां नाम तस्मिन् मन्त्रे नाम गङ्गे च इमं मे गङ्गे यमुने सरस्वती शुतुद्री इति एवं रीत्या मन्त्रः भवति सम्यक्। कथयति यमुने सरस्वती शुतुद्री इत्येतेषु एकैकस्मात् प्राचीनानां नाम सम्बोधने सन्ति एते सर्वेपि आमन्त्रितसंज्ञकाः वर्तन्ते। प्राचीनानां केषां गङ्गे यमुने सरस्वती इत्येषां सर्वेषां निघातः इत्यर्थः नाम एतेषां सर्वेषामपि निघातो भवति एवं खलु। पदात् परम् आमन्त्रितं निहन्यते इति आमन्त्रितस्य च इत्यस्य अर्थः खलु। अतः तत्र उच्यते सर्वेषां निघातः भवति इत्यर्थः। तत्र अग्रे कथयति शुतुद्रिशब्दस्य तु अनुदात्तत्वं न इति अविवादम् तस्य द्वितीयपादादिस्थत्वात् एवं खलु। इमं मे गङ्गे यमुने सरस्वती इति एकः पादः वर्तते। इमं मे गङ्गे यमुने सरस्वती 12 अक्षराणि अस्मिन् छन्दसि वर्तन्ते एवं खलु। जगति छन्दः अत्र वर्तते, वैदिकं छन्दः, लौकिकमपि अस्ति मानव इति द्रष्टव्यम्।
अस्तु, इतः अग्रे पुनः अत्र आरब्धं विषयं संस्मरन्तः अग्रे पुनः अत्र पठनीयं वर्तते। तद् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अयं षट्पञ्चाशः पाठः समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः।